ओ नम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुस्साक्षात्ब्रह्म तस्म श्रीगुरव नम वेद वेद्ये पर्यटन सिजाते दशरथात्मजे वेद प्राचेत सदासी साक्षात्मायणात्मा वामे भूमिसुता पुरस्तु हनुमान पश्चात सुमित्रा सुतः शत्रुघ्न भरतश्च पार्श्वदलयोर्वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम् काकपक्षधरं देवं वनमालाविभूषितम् श्रीरामं बालकं ध्याये बालकान्ते मुनीश्वराः यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारिपरिपूर्णलोचनं मारुतिन्नतराक्षसान्तकम् सभायै नमः। इतः पूर्वं बालकाण्डम् उद्दिश्य बालकाण्डमाधारीकृत्य तत्र विशेषविषयाः वक्तव्याः इति सूचितवान् अस्मि। तदनुसारेण विवाहप्रकरणपर्यन्तं पूर्वम् उक्तम्। इदानीं दशरथागमनसमनन्तरं चतुर्णाम् अर्थात् सीतारामाय इति निश्चितम्। दशरथागमनात् प्रागेव लक्ष्मणाय जनकमहाराजस्य औरसीकन्या दातव्या इति च दशरथ आगमनसमनन्तरं जनकसोदरस्य कुशध्वजस्य पुत्रिके माण्डवी श्रुतकीर्ति इति नाम्नि भरतशत्रुघ्नयोः दातव्ये इति च विश्वामित्रः उक्तवान्। तदनुसारेण सर्वैः अङ्गीकृतं। सर्वेऽपि वरवेषरूपधारिणः अर्थात् गोदानस्नातकव्रतादि कृत्वा वररूपधारिणः विवाहमण्डपे समागताः। ततः प्रभृति कल्याणविषये यद् जातं तत् इदानीं वक्तुमारभे। आरम्भश्लोकस्तु यस्मिंस्तु दिवसे राजा चक्रे गोदानमुक्तम् तस्मिंस्तु दिवसे शूरो युधाजितु समुपेयिवान् पुत्रः कैकेयराजस्य साक्षात् इत्यादिक वर्णनं कृतम्। दशरथस्य प्रियातिथिमुपस्थितं गौरवं चकार सम्मानं चकार इत्यादि स्वागतं चकार इत्यादि। तत्र विशेषः एतादृशः गोदानम् इत्यस्य यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम् इति वर्तते। अर्थात् वरः गोदानं दद्यात् गां दद्यात् इति अर्थं वदन्तः लोके दृष्टाः मया। परन्तु शास्त्रदृष्ट्या परिशील्यमाने स्नातकव्रतात् पूर्वं गोदानव्रतमिति एकं व्रतं वर्तते। तत्र यथा चौले शिरसि उत्पन्नानां केशानाम् उपनं यथर्षि शिखाधारणम् इत्यादि यत् प्रतिपादितं तद्वत् अस्मिन् गोदानव्रते प्रप्रथमतः एतत् श्मश्रूणां वपनम् अपेक्षते। तर्हि द्वादशवर्षीयः श्रीरामचन्द्रः इति तत्र विवाहसमये तस्य स्वरूपं वर्णितं वर्तते। द्वादशवर्षीयस्य श्मश्रुः उत्पद्यते वा इति चेत् मास्तु, संस्कारस्तु कर्तव्यः इति कृत्वा गोदानव्रतं यस्मिन् दिवसे राजा कृतवान् तस्मिन् दिवसे कौसलदेशात् अयोध्यानगरात् युधाजित् आगतः। कैकेयीराजस्य पुत्रः कैकेय्याः सोदरः सः प्रियातिथिः इति कलियुगे श्यालकः बुद्धिदाता इति वर्तते। अर्थात् सर्वं श्यालकेन सह सम्भाषते सर्वोऽपि इति भवतु। अत्र प्रियातिथिरूपेण प्रिया प्रियश्चासौ अतिथिः इति वा
क्रियासम्बन्धी अतिथिः इति वा यथा कथञ्चित् यतो हि कैकेयी कौसल्यासुमित्रापेक्षया प्रिया जाता सा च तदपेक्षया युवतिश्च वर्तते वस्तुतः कैकेय्याः कृष्णावतारे सत्यभामा तु किञ्चित् अहङ्कारविशेषोऽपि वर्तते अतः तदनुगुणतया प्रियातिथिः जातः इति तदा गौरवं कृतवान् उत्तरस्मिन् दिवसे पूर्वदिवसे गोदानव्रतम् अकरोत् उत्तरदिवसे विवाहवेदिका निर्मिता वर्तते यतो हि मखाहयति महाबाहो इति वाग्दानावसरे एव अद्य मखानक्षत्रं वर्तते मघानक्षत्रं वर्तते श्वः परश्वः उत्तर उत्तर फल्गुनी नक्षत्र भवति भगो यत्र प्रजापति अत्रापि रहस्यं वक्तव्यं ज्योतिषग्रन्थेषु पूर्वफल्गुन्याः अजयकपालात् देवता उत्तरफल्गुन्याः भगो देवता इति श्रुतौ वर्तते फल्गुनी नक्षत्रम् एकपालात् देवता फल्गुनी नक्षत्रं भगो देवता इति वर्तते तदेव वा अर्यमा इति वा अर्यमा पूर्वफल्गुनी नक्षत्रम् आम् पूर्व फल्गुनी नक्षत्रम् अर्यमा देवता फल्गुनी नक्षत्रं भगो देवता इति भगो यत्र प्रजापतिः इत्युक्तत्वात् उत्तरफल्गुनी नक्षत्र भगः अधिपतिः देवता परन्तु ज्योतिषशास्त्रग्रन्थेषु बहुषु पूर्वफल्गुनी नक्षत्रस्य भगो देवता उत्तरफल्गुनी नक्षत्रस्य अर्यमा देवता इति वर्तते दोवा ज्योतिषशास्त्रग्रन्थेषु तथा प्रतिपादितमिति नवया ज्ञायते पूर्वफल्गुनी नक्षत्रं तावत् विवाहस्य वा अन्येषां बहूनां कार्याणां च निषिद्धं वर्तते आधारप्रकरणे नक्षत्रविधानेऽपि पूर्वफल्गुनी नक्षत्रं संवत्सरस्य अन्तिमा रात्रिः अतः पूर्वफल्गुनी नक्षत्रं न पूर्वयो फल्गुन्यो लग्नेमादधीता इति निषेधोऽपि वर्तते भवतु अन्याधारविषये तद्भवतु पूर्वफल्गुनी नक्षत्रस्य अधिदेवता तावत् भगः इति प्रतिपादनं तावत् न युक्तम् इति भवतु इदानीं तत्र वेदिका सर्वं सज्जीकृता तस्मिन् समये वेदिकायां चतसृभिः कन्याभिः सहितः जनकः उपविष्टः वेदिकायाः बहिःप्रदेशे अर्थात् प्राङ्गणे तत्र दशरथादयः वसिष्ठादयः सर्वे उपविष्टाः तत्र वसिष्ठः प्रथमतः गत्वा तं जनकमहाराजं पृच्छति किमिति वाग्दानं त्वया कृतं विवाहं करिष्यामि आभिः कन्याभिः एतेषां आभिः कन्याभिः एतेषां वराणाम् इति मुहूर्तकालः आयाति इदानीमपि विवाहकाले एवं पश्यन्तु वाच् तद्वत् समयः आगच्छति भवान् किम् अस्मान् नाह्वयति किमेतत् इति तदा जनक किञ्चित् क्रुद्ध इव पृच्छति चेत् जनकमहाराजः वेदान्तविज्ञानी सः सर्वदा ब्रह्मस्वरूपः समाधिनिष्ठ इव भाति व्यवहारस्सर्वं जायते वेदान्ते इति चेत् व्यवहारपरित्यागः इति नास्ति व्यवहारपरित्यागमकुरुत्वैव वेदान्तविज्ञाने वर्तते सः वेदान्ति ब्रह्मणि मनसि ब्रह्मणि ब्रह्मध्यानमेव करोति इति सः पृच्छति सः एतत् राजकीयसम्भाषणं तस्य नायाति वा सः पृच्छति भवान् एवमेव आगतः किल वसिष्ठम् अहम् आगतं द्वारे कोऽपि प्रतिहारो वर्तते वा अन्तर्न गन्तव्यम् इति पृच्छन् कोऽपि प्रतिहारि कोऽपि न दृष्टः तर्हि किमेतत् आलस्यं भवता क्रियते अस्माकं तावत् पुरोहितेन ब्रह्मणा यदुच्यते तत् क्रियते वयं तु अत्र किं बहुकालात् पूर्वमेव
अत्र उपविशामः सर्वे कन्याः एव वर्तन्ते अपि च एताः कन्याः दीप्तावह्नेरिवार्चिषः अर्चिषः दीप्तवह्नेः दीप्ताः अर्चिषः इव अत्र तिष्ठन्ति भव अभिप्रायः जानाति वा दीप्ता अर्चिः कथं वर्तते प्रकाशं प्रकाशमानः वर्तते एते कन्याः एताः कन्याः सर्वापि सुवर्णवत् भासमानाः दृश्यन्ते तव वरौ भरतः रामश्च कालवर्णौ कृष्णवर्णौ मेघश्यामलः इति वर्णयन्ति किल तादृशौ वरौ हस्ते संस्थाप्य किम् अस्मान् पृच्छति वा इति सूचना इति यतोहि अत्र प्रसंगे तादृशसूचनाः बहवः बह्व्यः वर्तन्ते यथा भवतु अस्माकं तावत् ब्रह्मणा यदुच्यते तत्करणम् अस्माकम् आचारः भवान् आगत्य एवं कुरु इति उच्यते चेत् अस्माभिः क्रियते अस्माभिः स्वतः स्वातन्त्र्येण किं कर्तुं शक्यते इति अपृच्छत् स तदा वसिष्ठस्य दर्शनमात्रेण दृष्टिमात्रेण अनुमताः चत्वारोऽपि वराः वेदिकां प्रविष्टाः वेदिकाम् आरोहन् इत्यर्थो वक्तव्यः अनन्तरं तत्र सुवर्णस्तम्भैः सुवर्ण स्फटिकस्तम्भैः स्फटिकम् इत्येव खलु वदन्ति श्वेतरूपेण वर्तते सूर्यादि विग्रहरूपेण स्फटिकस्तम्भाः वर्तन्ते तासु एतासां कन्यानां प्रतिबिम्बाः अपि वर्तन्ते तत्र प्रपा मध्ये इति वर्णितं प्रपा इति चेत् घर्मकाले अर्थात् उष्णकाले अर्थात् ग्रीष्मर्तौ प्रत्येकतया पानार्थं दीयमानाः प्रदेशाः उच्यन्ते सामान्यतः परन्तु अत्र केवलं शाला विवाहवेदिकास्वरूपमेव अर्थः प्रपामध्ये तु विधिवत् इति तत्र वर्तते एवं रत्नस्तम्भैः स्फटिकस्तम्भैश्च अलङ्कृता वेदिका वर्तते तत्र प्रतिबिम्बरूपेण कन्याः दृश्यन्ते तत्र जनकमहाराजः एकं वाक्यम् अवोचत् रामं प्रति इयं सीता मम सुता सह धर्मचरी तव प्रतीक्ष जैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेव अनुगता सदा इत्युक्त्वा प्राक्षिपद् राजा मन्त्रपूतं जलं तदा तत्र कन्यादानसमये महासङ्कल्पप्रहृति इत्यादि यद्युच्यते तत्सर्वं मन्त्रपूतं यज्जलं तत् हस्ते गृहीत्वा सीतायाः अञ्जलिं तस्य हस्ते निक्षिप्तवान् इति अस्य श्लोकस्य कः अर्थः इयं सीता अस्याः नाम सीता इति मम सुता पिता एवं उक्ति किल इयं सीता मम सुता सहधर्मचरी तव एषा सहधर्मचारिणी भविष्यति सहधर्मचारिणी इति कुतो वा वक्तव्यम् इति चेत् विवाहसङ्कल्पे धर्मप्रजासम्पत्त्यर्थं स्त्रियमुद्वहे इति सङ्कल्पः धर्माचरणसिद्ध्यर्थं सन्तानसिद्ध्यर्थं धर्मप्रजयोः सम्पत्त्यर्थम् अथवा धर्मप्रजारूपसम्पत्त्यर्थम् अथवा धर्मप्रजासम्पत्त्यर्थं विवाहमकृत्वा यदि सन्तानम् उदेति तदा धर्मप्रजा न भवति यतः अन्यगोत्रीयां स्वगोत्रीयस्थानीया स्वगोत्रस्थानीयां कृत्वा तस्यां यदि सन्तानम् उत्पद्येत तर्हि एतद्गोत्रीया प्रजा भवति एतत् सप्तपदिसमनन्तरं गोत्रविपर्यासो जायते इति धर्मशास्त्रेषु वर्तते अतः सहधर्मचारिणी अत्रापि कश्चन विशेषः धर्माचरणम् इति यत् तद् स्वहस्ते वर्तते स्वेच्छया
प्रजोत्पत्तिरिति स्वहस्ते नास्ति यतः ईश्वराभ्यनुज्ञा अपि तत्र वक्तव्या यदि ईश्वराभ्यनुज्ञयो अनुज्ञायां कश्चन दोषः अर्थात् लोपः स्यात् तदर्थं पुत्रकामेष्टिः अहोस्तु अवहरिमुषपारायणम् इत्यादि पुत्रार्थं प्रयत्नम् अपेक्षते प्रयत्नः अपेक्षते अतः सहधर्मचारिणी इत्येव लोके व्यवहारः प्रजायाः नित्यत्वं वक्तुं न शक्यते यदि परमेश्वरानुग्रहः अवश्यम् उत्पद्यते सः अन्य विषयः अतः सहधर्मचारिणी इत्येव लोके अभिव्यक्तिः एतादृशलक्षणेन विवाहेन ऊढा या कन्या इदानीं गृहिणी भवति तेन तया सह उपविश्य धर्मपत्नी समेतोऽहम् इति वक्तुं शक्यते अतः धर्म सहधर्मचरितवा इत्युक्तवान् प्रतीच्छजैनां मनसा पूर्णतया एनाम् इच्छन् स्वीकुरु प्रतीच्छा इति चेत् स्वीकुरु इति एतावन् मात्रं लिखन्ति तत् इच्छापूर्वकं स्वीकुरु इत्यर्थः इषधातुरेव तत्र प्रयुक्तः प्रतीच्छजैनां भद्रन्ते अर्थात् प्रेम्णा स्वीकुरु इति तात्पर्यम् चेत् तव भद्रं भवति विवाहानन्तरं भद्रमेव खलु विवाहः जातः इति चेत् पाणि गृह्णीष्वपाणिना हस्तेन हस्तग्रहणं कुरु यतोहि पाणिग्रहणाख्यं कर्म करिष्यमाणः इति अस्य विवाहस्य नामैव पाणिग्रहणाख्यं कर्म इति सङ्कल्पे उच्यते अतः एवं धर्मप्रकारेण स्वीकुरु पतिव्रता महाभागाः एषा पतिव्रतारक्षणयुक्ता यतोहि गृहे सर्वेऽपि पतिव्रताः एव वर्तन्ते स्त्रियः ताः दृष्ट्वा एषा कीदृशी भवति यथा माता यथा मातुदानी इत्यादयः अथवा मातुश्वसा इत्यादयः यथा वर्तन्ते तदे स एव आचारः अस्यापि आयाति इति कृत्वा महाभागाः एषा भाग्यवती महान् भागः यस्याः महाभागा इति खलु वक्तव्यं कीदृशो भागः इति महान् कथं भवति इति यदा नारदेन उपदिष्टोऽहं शिवधनु को वा आरोपयेत् तस्मै कन्यां दास्यामि इति प्रतिज्ञातं मया तदर्थं बहवः आगत्य प्रयत्नं कृतवन्तः अकुर्वन् तत्र रामायणान्तरे रावणोऽपि आगतः इति तस्य हस्तौ धनुषः अधोभागे बद्धौ तत् स्वीकर्तुं नाशकतु इत्यादि वर्णनमपि वर्तते भवतु सर्वेपि अजयिनः एव संवृत्ताः एकोऽपि उत्थापयितुमपि न शक्नोति आरोपयितुं को वा शक्नुयात् तादृशप्रतिज्ञा रामेण धनुः आरोपितम् इति कृत्वा सिद्ध्यति इति चिन्त्यमाने एषः व्यक्ति नाहं उद्वाहं करिष्यामि एनाम् इत्यवोचत् तर्हि कं करिष्यसि अयं विषयः अयोध्याकाण्डे अत्रिमहर्षि आश्रमे अनसूया पृच्छति सीता तव विवाहप्रसङ्गः कथं जातः त्वयैव उच्यते चेत् मया सन्तोषरूपेण बहु विचित्रं वर्तते इति बहुभिः श्रावितं त्वयैव उच्यते चेत् वास्तविकं वृत्तान्तम् अहं ज्ञातुमिच्छामि तदा सीता वक्ति एनां विवाह भार्यारूपेण स्वीकुरु पत्नीरूपेण स्वीकुरु इति चेत् मा इत्यगोचत् अयं रामचन्द्रः तद् कुतः इति चेत् जीविते विवाहं न करिष्यसि वा न करिष्यामि तर्हि कापि अन्या तव मनसि वर्तते वा विवाहाय न प्रेमापि नास्ति कस्यामपि परन्तु एनां विवाहं न करिष्यामि तर्हि कथं कां करिष्यसि मम पित्रा या आज्ञाप्यते सा तां स्वीकरिष्यामि इत्यवोचत् तदा दूताः प्रेषिताः तस्मिन् समये विश्वामित्रोऽपि अवोचत् मयाप्युक्तमिति वद दशरथं प्रति इति कुतः इति वसिष्ठेन स्पर्धा वर्तते अस्य वसिष्ठः मनुप्रभृति प्रतिपुरुषं पुरोहितो भूत्वा तत्र कालयापनचक्रे
कुतः रामः अवतरिष्यति साक्षात् परमात्मा भूलोके तस्य सामीप्यं सिद्ध्यति तस्य गुरुः भविष्यामि इति चिन्तयित्वा विश्वामित्रः किमकरोत् मध्ये आगत्य गुरुरप्यभूत् विश्व वशिष्ठेन यानि अस्त्राणि अनुपदिष्टानि तानि सर्वाणि उपदिदेश अपि च चतुर्नामपि विवाहयाज्ञा अनेनैव कृता जनकसकाशे रामः इति चेत् रावणस्य मरणहेतुत्वात् रामः इति उपनिषदि व्याख्यातम् रावणमरणं कथं सिद्ध्यति सीताविवाहेनैव सिद्ध्यति सीतां यदि विवाहं न कुर्यात् तर्हि कथं सिद्ध्येत् अतः रामावतारप्रयोजनभूत रावणमरणहेतुभूत सीतायाः रामेण साकं विवाहम् अहं कारयिष्यामि इति तस्य अभिप्रायः अतः प्रतिच्छेदेनां भद्रं एनां स्वीकुरु इति अतः विश्वामित्रः वसिष्ठः एकषष्टिपुरुषपर्यन्तं पुरोहितो भूत्वा एवं रामसान्निध्यं प्राप्तवान् रामगुरुत्वं लब्धवान् अहं साक्षादागत्य गुरुत्वमपि लब्धवान् अवतारप्रयोजनसिद्धिमपि मम कारणेनैव सर्वं जातम् यतो हि विवाहं करिष्यामि यस्य विषये इति न समानीतः यागरक्षणं कर्तव्यमिति समानीतः तदनु केवलं तत्र यागो भवति पश्यामः इत्येतदर्थम् आगतम् सीतायाः स्वयंवरः इति कविः कवयः लिखन्ति स्वयंवरो नास्ति तस्याः तृतीयवर्षप्रभृति एनाम् अस्माकं देहि अस्माभ्यास्मिशं देहि इति बहुभिः याचिता एषा चेत् धनुः इति वर्तते इति चेत् सर्वे पलायिताः इति इदानीं मम प्रतिज्ञाभङ्गो नास्ति इति चिन्तयित्वा रामः धनुः उत्थापयति आरोपयति स्म इति कृत्वा अस्मै दातुं मया इष्टम् परन्तु नाहं करिष्यामि इत्युच्यते दशरथेन किमुच्येत को वा जानीयात् तदा पक्षपर्यन्तं मध्ये कालः जातः एते सर्वे तत्र गत्वा तमुक्त्वा सः सर्वं समानीय सम्भारादिकं समानीय आगतः तदनन्तरं खलु तृतीये दिवसे अयं विचारः अतः दशरथेनापि अङ्गीकृतं मम प्रतिज्ञावूढा शिवधनुरारोपणं यः करोति तस्मै एव कन्या देया इति नारदवचनमपि योग्यवरलाभः जातः अन्यथा तस्याः बलं बहु वर्तते तादृशबलवत्याः सामान्यपुरुषैः विवाहः इति चेत् तत् भाग्यं न भवति किल एतादृश मल्लयोद्धरी यदि स्यात् तस्यै कञ्चन बालकमिव कृशम् इव वर्तमानं यदि कन्यां दास्यामः युज्यते वा कनीयसी वरयितव्या इति सूत्रेषु वर्तते स्वस्मात् वयसापि कनिष्ठा वयसा कनिष्ठापि शारीरेण बृहति इति वर्तते चेत् तदपि न योग्यं वयसा शरीरप्रमाणेन च कनिष्ठा स्यात् इति तत्र नियमितं वर्तते अत एव शिल्पशास्त्रेऽपि एता कर्णाग्रपर्यन्तं कर्ण आरम्भपर्यन्तं भुजस्कन्धपर्यन्तं वा स्त्री स्यात् पुरुषस्य इति नियमः तत्र प्रतिपादितः वर्तते प्रतिपादितो वर्तते अतः एषा महाभाग योग्यवरलाभेन इत्येतदर्थं महाभाग छायैव अनुगता सदा सर्वदा त्वाम् अनुकरोति न तु व्यतिरेकं वदति न तु व्यतिरेकं करोति वा छाया यथा अस्माभिः हस्तः एवं प्रचाल्यते चेत् छायापि हस्तप्रचालनं करोति तादृक् छायैव अनुगत एव शब्दोऽपि वर्तते किल पतिव्रता पतिव्रतालक्षणं जातं ज्ञायते जातकादपि जातकचक्रादपि ज्ञायते च यदि सम्यक् पश्येत महाभागः छायैव अनुगता सदा इत्युक्त्वा प्राक्षपद्राजा इति कन्यां दत्तवान् इति रामायणे यस्य यस्य सर्गस्य पारायणं क्रियते चेत् यद्यत् फलं सिद्ध्यति इति केवलम् उमासंहितायां वायुपुराणे प्रतिपादितं वर्तते तत्र एष सर्गः विवाहलाभाय भवति कन्यायाः वा वरस्य वा
विवाहलाभाय योग्यवर योग्यवधू सहित विवाहलाभाय एष सर्गः पारायणं कार्यः इति चेत् इदानीं नास्तिकाः आगताः सर्वदा अस्माकं नास्तिकाः वर्तन्ते एव किल कृतयुगादारभ्य एतावत्पर्यन्तं वर्तन्ते एव ते अवोचन् तत्र सर्गे अयं श्लोकः बहु प्रधानभूतः ते वदन्ति सर्वोपि वाचारम्भः वाचा किमपि कर्तुं शक्यते इयं सीता अस्मिन् श्लोके प्रतिपदं व्यर्थमेव इति वदन्ति कियत् कथम् इयं सीता इति खलु अवोचत् सामान्यतः लोके विवाहाय कन्यादर्शनार्थं गताः किं पृच्छन्ति किं नाम तव इत्येव खलु तर्हि इदानीं किञ्चिन्न्यूनतया दशाधिकदिवसाः गताः जनकदेशम् आगत्य रामस्य दशाधिकदिवसेषु च सा सीतानाम्नी इति न जानाति वा इयं सीता इति कथनं कुतः एवं नामापि अज्ञात्वा वेदिकापर्यन्तं विवाहवेदिकापर्यन्तम् आगच्छति वा यः कोऽपि अथवा एतेषां विवाहः अद्यकालवत् बहु प्राचीने काले मासद्वयाद्वा मासत्रयाद्वा निश्चित्यं तथा नास्ति इति चेदपि दशाधिकदिवसाः तत्र अवसतयं विश्वामित्रेण साकम् इमा एषा कन्या सीता दीयते इति च प्रथमं पृष्टः तदा मा इति नकारम् अवोचत् रामः कुतः दशरथस्य आज्ञार्थम् तद् इयं सीता इति सीतामात्र सीताशब्दकथने किं प्रयोजनम् अथवा इयं सीता इति निर्देशः कृतः निर्देशस्य किं प्रयोजनं वरस्य अग्रे वरस्य पुरतः का तिष्ठति अन्या तिष्ठति वा अहोसु अन्याः तिष्ठन्ति वा इति कृत्वा इयं सीता इति पदं व्यर्थं मम सुता इति अनन्तरम् अवोचत् वस्तुतः अस्य पुत्री वा एषा भूमौ लब्धा अयं वेदान्ती इति कृत्वा अत्र निवसति चेत् श्रेयो भवति धर्म अर्थात् ब्रह्मज्ञानिनः गृहे एषा वर्तते चेत् श्रेयः कामुकानाम् अहोस्तु अर्थप्रयोजनवताम् इत्यादिषु वर्तते चेत् नाशो भविष्यति इति च अन्यत्र वर्णितं वर्तते अतः आकाशवाणी अवोचत् जनकमहाराजस्य पुत्री इति वार्ता भवतु मम सुता इति किं सत्यं वा असत्यं वा एतद् वचनं मम सुता सहधर्मचरी तव इति इदानीं वक्ति सहधर्मचारिणी इति अस्माभिः चिन्त्यते यथा एम् ए परीक्षाम् उत्तीर्णः तद् अयम् एम् ए इति सहधर्मचारिणीत्वं यं कमपि पुरुषं उद्वाह्य कञ्चित् कालं चरति चेत् तदानीं सहधर्मचारिणी सम्यक् भवति धर्माचरणं करोति इति वक्तुं शक्यते इदानीमेव किं सहधर्मचारिणी इति वदति एवं सहधर्मचारिणी इति चेत् भार्या इति निघण्टो लिख्यते किल तद्वत् वक्ति वा अपि च धर्मप्रजासम्पत्त्यर्थं स्त्रीजमत्वे इति सङ्कल्पे एव उक्तं किल तर्हि कुतो वा इदानीं सहधर्मचारी भवति इति कथनं किं प्रयोजनम् अवसरं भविष्यति वा अवसरो वा नास्ति अतः तदपि पदं व्यर्थमेव इयं सीता मम सुता सहधर्मचरी तव इति अयुक्तानि पदानि अनन्तरं प्रतीक्ष चैनाम् इति वर्तते एनां प्रतीक्षा प्रेम्णा स्वीकुरु इत्यर्थो वक्तव्यः प्रेम्णा स्वीकुरु इति चेत् यः कोऽपि आधुनिककाले तादृशभ्रष्टाः वर्तन्ते इति चेत् अन्यो विषयः विवाहसमये तदपि प्रथम विवाह एव रामचन्द्रस्य द्वितीयविवाहो जातः इति न चिन्तनीयः तत्र प्रथमतः विवाह कार्यक्रमः तत्र जायते तस्मिन् समये वधूवरयोः मनः कीदृशं भवति वरेण साकं सम्बन्धः मम वध्वा साकं सम्बन्धः मम आवयोः मध्ये कदापि करहो मा भूत् कदापि तस्याः अप्रियं न करिष्यामि इत्येवम् आलोचनाः वर्तन्ते
प्रतीच्छचैनाम् इति किं वदति प्रेम्णा स्वीकुरु इति अर्थः कुतो वक्तव्यः इति चेत् अपि च प्रेम्णा स्वीकुरु इत्युक्तिमात्रेण एनां प्रेम्णा स्वीकुरु इत्युक्तिमात्रेण प्रेम उत्पद्यते वा लोके तत्तु मानसिकव्यापार इव चिन्तनीयं किल तस्य गुणाः वा रूपं वा औषधविद्या वा इत्यादि दृष्ट्वा प्रेम उत्पद्यते अत्र तादृश अवकाशः न जातः एतावत्पर्यन्तं सीतां न दृष्टवान् एतावत्पर्यन्तम् अतः प्रतीच्छचैनाम् इति वक्तव्यं नास्ति भद्रन्ते आस्तिकमहाशयैः श्रीरामः साक्षात् परमात्मा नारायणः भूलोके अवतारितः इति खलु उच्यते साक्षात् नारायणः भूलोके आगतः इदानीम् अस्य कन्यादानयोग्यता आगता प्रारब्धादिवशात् अदृष्टवशात् किमपि प्रारब्धम् अदृष्टमिति केवलं भेदो अत्यन्तभेदो नास्ति चेत् भद्रन्ते इति परमात्मानम् आशीर्वक्तुम् अयं प्रभवति वा साक्षात् नारायणः समागतः दर्शनं दत्तः तत्र दर्शने समागतः अयो नमस्कारः परमेश्वरः इत्येवं वदन्तो दृश्यन्ते लोके अपि च साक्षात् लक्ष्मीनारायणस्वरूपाय वराय इति वदन्ति तादृशस्वरूपम् अयं विवाहात् प्रागेव आशीर्वचनं कर्तुं समर्थो भवति वा मानवमात्रः भद्रन्ते आशीर्योग्या वा नास्ति प्रदेशजनान् भद्रन्ते पाणिं गृह्णीष्व पाणिना इति वदति अरे हस्तं गृह्णीष्व इति लोके वदामश्चेत् हस्तेन गृह्णाति वा पादेन वा शिरसा वा गृह्णाति वा लोके यः कोऽपि सहायार्थं पाणिं गृह्णीष्व पाणिना पाणिं हस्तं गृह्णीष्व ग्रहणं कुरु पाणिना हस्तेन इति वदति किं हस्तेन विना भुजाभ्यां कमपि गृह्णाति वा कोऽपि शिरसा गृह्णाति वा पादाभ्यां गृह्णाति वा किमेतत् पाणिं गृह्णीष्व पाणिग्रहणमिति नामैव तस्य कर्मणः इति पाणिगृहीष्व पाणिना इति किं प्रयोजनम् अपि च पतिव्रता इदमपि वन् आफ् दि सर्टिफिकेट्स् पतिव्रता इति कथं ज्ञानीयते जानाति इदानीं पतिमेव अनुव्रता भूत्वा वर्तते इति कदा वक्तव्यं विवाहानन्तरं दश वा विंशतिर्वा वर्षाणि गतानि चेत् बहु योग्या सुकर सम्यक् गृहकार्याणि करोति पदम् अनुकरोति इत्येवं वक्तुं शक्यते इदानीं नास्ति महाभागा बहु अदृष्टवती इति भाग्यं वर्तते अस्याः किं भाग्यं लोके सीतारामयोरिव संसारसिद्धिरस्तु इति कोऽपि आशीर्वदति वा विवाहसमनन्तरं त्रयोदशवर्षपर्यन्तम् अयोध्यावासः अनन्तरम् अरण्यगमनम् तत्र त्रयोदशवर्षपर्यन्तं रामेण सह वसति रामेण सह तिष्ठति रावणः अपजहार एवं संवत्सरानन्तरम् आगतः रामः सापि समानीता तत्र त्वां न स्वीकरिष्यामि इति वदति अनन्तरम् अग्निप्रवेशः वेदतु लोके यः कापि या कापि अग्निप्रवेशं कृत्वा पुनरागन्तुं शक्नोति वा एवं ततः परं किं जातं यावत् गर्भोत्पत्तिर्जाता तावत्पर्यन्तं संसारः जातः तेषां तयोः यदा गर्भोत्पत्तिः केनापि मूढेन किमपि उक्तमिति कृत्वा अरण्यवासः सञ्जातः अरण्यवासः वाल्मीक्याश्रमे परित्यागः तत्र उत्पत्तिपुत्रोत्पत्तिः इत्यादि सर्वं जातं कुशलभौ जातौ रामायणं रचितवान् वाल्मीकिः तयोः उपदेशकृतः तौ आगत्य रामसमीपे गानं चक्रुः चकार चक्रतुः तदनन्तरं रामः वाल्मीक्याश्रमपर्यन्तं गतः तदा सा भूमौ विवरं स्वीकृत्य तस्मिन् प्रविष्टा न तु पुनः रामसमागमः वाल्मीकिरामायणानुसारेण ततः पूर्वं वर्तमानेषु रामावतारेषु यत्र कुत्रापि समागमः स्याद्वा अन्यो विषयः इदानीम् अस्माभिः वाल्मीकिरामायणश्लोकमधिकृत्यैव खलु उच्यते
तर्हि एतादृशसंसारः केनापि अभिलष्यते वा कोऽपि अभिलषति वा किमेतद्भाग्यम् अत एव आशीर्वचनसमये सीतारामयोरेव अन्योन्यं प्रीतिरस्तु इत्येतां मात्रमेव वदन्ति सीतारामयोरेव संसारयात्रा भवेत् इति न कोऽपि अभिलषति न कापि अभिलषति कियत् प्रेम वर्तते चेत् किं प्रयोजनं सामीप्यं बहुकाले नास्ति इति चेत् अतः महाभागः इति किम् उच्यते छायेव अनुगता सदा इति एकं वाक्यं छाया यत्र ज्योतिर्वर्तते तत्र दृश्यते एव दिवा वा रात्रौ वा तद्वत् यदि जाया अथवा पत्नी सहवासम् अपेक्षते तर्हि कोऽपि संसारं करोति वा आफीस् गन्तव्या लोके पश्यन्तु अथवा व्यवसायार्थं क्षेत्रं गन्तव्यम् अहमपि यज्ञे यथा पत्नी अन्वारभ्य आगच्छति तद्वत् आगच्छति इति चेत् यत्र कुत्रापि शक्यते वा संसारं कर्तुं छायैव अनुगता सदा किमेतत् पत्नी पत्नीस्थाने वसति चेत् सम्यक् सर्वदा तयैव सह तिष्ठामि इति चेत् मेण्टल् आयाति एवं नु अतः अयम् अस्मिन् सर्गे महामन्त्ररूपोऽयं श्लोकः इति यदुच्यते तत्सर्वं भ्रष्टम् इति नास्तिकानां व्याख्या इति चेत् तस्य समाधानं वक्ष्यामः इति अष्टोत्तरशतम् अर्थाः अस्मिन् श्लोके विचारिताः अष्टोत्तरशतम् इयं सीता